अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः अनुष्टप् चामुण्डा देवता अङ्गन्यासोक्तो मातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्ब प्रीत्यर्थे जपे विनियोगः। मार्काण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्याचिदाख्यातं तन्ने ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देवास्तु कवचं पुण्यं तष्टिषु महामुने। प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गप्रकीर्तिता। उक्ता नैतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयत्राशरणं गता। नातेषं जायते किञ्चित् शुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि। यस्तु भक्त्या स्मृता नूनं तेषां सिद्धिप्रजायते। प्रेतसंस्था तु चामुण्डा वाराहि महिषासना ऐन्द्रिगजा समारूढ वैष्णवी गरुडासना माहेश्वरी वृषारूढ कौमारी शिखिवाहना ब्राह्म्यंस समारूढ सर्वाभरणभूषिता नानाभरणशोभाढ्य नानारत्नप्रशोभिता दुष्यन्ते रथमा समारूढा देवीः क्रोधसमाकुला। शङ्खं चक्रं गदां शक्तिं हलयं च मुसलायुधं केटकं तोमरं चैव परशं पाशमेव च कुन्तायुधं त्रिशूलं च शाग्नमायुधमुत्तमं दैत्यानां देहनाशाय भक्तनामभयाय च धारयन्तायुधानित्यं देवानां चायिताय वै। महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्ष्य शत्रूणां भयवर्धिनी। प्राच्यां रक्षतु मामेन्द्रज्ञयामग्निदेवता दक्षिणेवतु वाराहि नैऋत्यां खड्गधारिणी प्रत्यां वारुणी रक्षद्वायुव्यां मृगवाहिनी उदिच्यां रक्ष कौबेरी ईशान्यां शूलधारिणी ऊर्ध्वब्रह्माणि मे रक्ष ततस्तु विष्णुवी तथा एवं दश दिशो रक्ष चामुण्डा शवाहना। जया मे अग्रतस्तातु विजया पातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखां मे द्योतिनी रक्षद्मामूर्ध्ववस्थिता मालाधरी ललाटे च भ्रूवेक्षद्यशस्विनी त्रिनेत्रा च भ्रूमध्ये मघण्टा च नासिके शङ्खिनी चक्षुषो मध्यशो श्रुत्वा द्वारवासिनी कपालौ कालिका रक्षत्कर्णमूले तु शाङ्करी नासिकायं सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायं च सरस्वती दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षि चुबकं रक्षद्वाञ्चं मे सर्वमङ्गला ग्रीवायं भद्रकाली च पृष्ठवंशधनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी खड्गधारिण्या भौ स्कन्दौ बाहुमी वज्रधारिणी हस्तयोर्दण्डिनी रक्षदम्बिका चाङ्गुलीस्तथा नकां चूलेश्वरी रक्षत् कुक्षं रक्षन्मलेश्वरी स्तनौ रक्षन् महालक्ष्मी मनःशोकविनाशिनी हृदयं ललिता देवी उदरं शूलधारिणी नाभौ च कामिनी गुह्यं गुह्येश्वरी तथा कट्यां भगवती रक्षज्जानुनि विन्ध्यवासिनी भूतनाथा च मेढ्रं मे ऊरुमैषवाहिनी जङ्घे महाबला प्रोक्ता सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादौ चामिता तेजसी पादाङ्गुलिः श्रीमन् रक्षेत् पाददस्तलवासिनी नखादंष्ट्राकराळी च केशोर्धकेशिनी रोमकूपेषु कौबेरित्वं च वागीश्वरी तथा रक्तमज्जावसा मांसनित्यमेस्दांशि पार्वती अन्त्राणि कालरात्रिश्च पितं च मुकटेश्वरी पद्मावती पद्मकोशे कपे चूडामणिस्तथा ज्वालामुखी नखज्वालः वेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षच्चायं चत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मचारिणी प्राणपानौ तथा व्यानं समोनोदानमेव च यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु वैष्णवी गोत्रमिन्द्राणि मे रक्षत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षन् महालक्ष्मी भार्यं रक्षतु भैरवी मार्गं क्षेमकरी रक्षद्विजया सर्वतस्थिता रक्ष ईनन्तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ति पापनाशिनी पदमेकं नागचेत्तु यदिशुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रार्थ गच्छति तत्र तत्रार्थलाभच्च विजयः सार्वकामिकः यं यं कामयते कामं तं तं प्राप्नोति निश्चितं परमेश्वरमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मत्सङ्ग्रामैष्टपराजिता त्रैलोक्ये तु भवेत्पूजकवचनावृता पुमान् इदं तु देव्या कवचं देवनामपि दुर्लभं या पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः देवी कला भवेत्यस्य त्रैलोक्यष्टपराजिता जीवेद्वर्षशतं सागरमपमृत्युवर्जितः नश्यन्ति व्याधयः सर्वे लूतविस्फोटकादयः स्थावरजङ्गमं वापि कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः केचराश्चैव जलचिच्चोपदेशिका सहजा कुलजा माला शाकिनी डाकिनी तथा अन्तरिक्षचराघोरजाकिन्यश्च महाबलः ग्रहभूतपिशाचश्चेक्षगन्धर्वराक्षसः ब्रह्मराक्षसवेताळकूष्माण्डभैरवादयः। नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। मानोन्नति वैद्येजोवृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपेत् सतीं चण्डीकृत्पातु कवचं पुरा यावद्भूमण्डलं दत्तस्य शीलवनकाननं। तावित्तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रकी देहान्त्यपरमं स्थानं यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामायप्रसादतः। वराहपुराणे हरिहरब्रह्मविरचितं देव्या कवचं श्रीवराहपुराणे हरिहरब्रह्मविरचितं श्रीचण्डीकवचं सम्पूर्णं। शिवार्पणमस्तु, शिवार्पणमस्तु, शिवार्पणमस्तु। हर हर महादेव, हर हर महादेव।